या कुन्देन्दु तुषारहार धवला सर्वमंगल मांगళ్యే शिवे सर्वार्थ साधके शरण्ये त्रयंबके देवी नारायणी नमोस्तुते। ఆ అమ్మ జగదాంబ ఆ చండీమాత శాస్త్ర చండీ యాగాన్ని నిర్వహిస్తున్నాం। మరి మనం రెండవ రోజు ఉన్నాం। మరి ఋత్విక్కులంతా ఎంతో భక్తి శ్రద్ధలతో ఈ రెండవ రోజు ఇప్పుడు చూసుకుంటే 3 లక్షల మూలమంత్ర జపాన్ని జపిస్తూ ఉన్నారు। ఓం ప్రాతరగ్నిం ప్రాతరిందగో హవామహే ప్రాతర్మిత్రా వరుణా ప్రాతరశ్వినా ప్రాతర్భగం భూషణం బ్రహ్మణస్పతిం ప్రాతః సోమముతరుద్రం హువేమ ప్రాతర్జితం భగముగ్రగో హువేమ వయం పుత్రమదితేర్యో విధర్తా ఆర్ధశ్చిద్యం మన్యమానస్తురశ్చిద్రాజా చిద్యం భగం భక్షేత్యాః భగప్రణేతర్భగ సత్యరాధో భగేమాన్ధియముదవదన్నః భగప్రణో జనయగోభిరశ్వైర్భగప్రణుభిర్నువంతస్యామా వేదానీం భగవంతస్యామోద ప్రపిత్వ ఉత మధ్యే అన్హా భగవన్ సూర్యస్య వయం దేవానాగం సుభతో స్యామా భగ ఏవ భగవాగో అస్తు దేవాస్తేన వయం భగవంతస్యామా భగ సర్వ ఇజ్జో హవేమిసనో భగపుర ఏత భవేహ ధ్వరాయోషసో నమంతదధిక్రావే వశుచయే పదాయా అర్వాచీనం వసువిదం భగన్నో రథమివాశ్వవాదిన ఆవహంతో అశ్వావతీర్గోమతీర్న ఉషాసో వీరవతీ సదముచ్ఛంతు భద్రాః విశ్వదః ప్రపీనా యోయం పాదస్వస్తిభిः సదా నః వ్యోమాగ్నే భాగినగో సంతమథా భాగం జిగీరుషతి భాగమగ్నే తం గురు మామగ్నే భాగినం గురు శన్నో మిత్రశ్యం వరుణః శన్నో భవత్వర్యమా శన్న ఇంద్రో బృహస్పతిః శన్నో విష్ణురుక్రమః నమో బ్రహ్మణే నమస్తే వాయో త్వమేవ ప్రత్యక్షం బ్రహ్మాసి త్వమేవ ప్రత్యక్షం బ్రహ్మ వదిష్యామి అర్థం వదిష్యామి సత్యం వదిష్యామి తన్మామవతు భక్తారమవతు అవతు మామవతు భక్తారం ఓం శాంతి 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 భద్రం కర్ణేభిః శృణుయామదేవాః భద్రం పశ్యేమాక్షభిర్యజత్రాః స్తుష్టువాగుంసస్తనూభిः యసేమదేవహితం యదాయుః స్వస్తి న ఇంద్రో వృద్ధశ్రవాः స్వస్తి నః పూషా విశ్వవేదాః స్వస్తి నస్తార్క్ష్యో అరిష్టనేమిః స్వస్తి నో బృహస్పతిర్దధాతు ఓం శాంతి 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 హరిత్వమాపన్నైః సహస్రయుగ నిర్విభ్రాష్టివసనః ఆయుష్వేదసి గద్రుకః సంవత్సరో విశో వర్ణైః యాస్తేనుచరాస్తవ సుబ్రహ్మణ్యో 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 వదతి వల్గువో గృహే దేవా పుత్రార్షయస్తచ్ఛృణోతన సుబ్రహ్మణ్యమంగిరసోవో అస్తు ప్రతిగృహ్ణేతమానవం సోమేధసః
त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् शङ्कारोपेण मच्चित्तं पङ्गीकृतमभूद्यया शङ्करीयस्य सामाया शङ्कराचार्यमाश्रये प्रह्लादवरदो देवो यो नृसिंहः परो हरिः नृसिंहोपासकन्नित्यन्तं नृसिंहगुरुं भजे सच्चिदानन्द शिवाभिनव्य नृसिंह भारत्यभिधान यतीन्द्रानिधीन् मन्त्रनिधीन् सदात्मनिष्ठान् भजे मानव शम्भुरूपान् मध्याह्ननिरतं विषयेभ्यः पराङ्मुखम् नौमि शास्त्रेषु निष्णातं चन्द्रशेखर भारती विवेकिनं महाप्रज्ञं धैर्योदार्यक्षमानिधिं सदाभिनवपूर्वन्तं विद्यातीर्थगुरुं भजे अज्ञानाञ्जाह्नवीतीर्थं विद्यातीर्थं विवेकिना सर्वेषां सुखदं तीर्थं भारती तीर्थमाश्रये विद्याविनय सम्पन्नं वेदरागं विवेकिनं वन्दे वेदान्ततत्त्वग्र भारती पंचाशल्लिपिभिर्विभक्तमुखदो पन्मध्यवक्षस्थला स्वन्मौलिनिबद्धचन्द्रशकलामापीनतुङ्गस्तनी मुद्रामक्षगुणं सुधाट्य कलशं विद्याञ्च हस्ताम्बुजैः प्राणां विषयप्रभां त्रिनयनां वाग्देवतामाश्रये पद्मासनस्थं शशिधरमगुणं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहं साङ्कुशं वामभागे ज्ञानालङ्कारयुक्तं स्फटिकमणिनिभं पार्वतीशं नमामि आरोग्यं पद्मबन्धुर्वितरतु नितरां सम्बरं शीतरश्मिः भूलाभं भूमिपुत्रः सकलगुणयुतां वाग्विभूतिं च सौम्यः सौभाग्यं देवमन्त्रे रिपुभयशमनं भार्गवः शौर्यमार्किः दीर्घायुः विपुलतरयज केतुराचन्द्रतारम् अरिष्टानि प्रणश्यन्तु दुरितानि भयानि च शान्तिरस्तु शुभं मेस्तु ग्रहा कुर्वन्तु मङ्गलम् कर्मणा न प्रजया धनेन त्यागेनैकेन अमृतत्वमनशुः हरेण नागन्निहितं गुहायां विभ्राजते तद्यतयो विशन्ति वेदान्तविज्ञानसुनिश्चितार्था सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ब्रह्मलोके दुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे चक्रं विपापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्य सद्गुस्थान् तत्रापि लक्रं गगनं विशोकस्तस्मिन् यदन्तस्तदुपासितव्यं यो वेदादौ स्वरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः श्रीमत्परमहंस परिव्राजकाचार्यवर्या वाक्य प्रमाण पारावारपारिणा नियमासन प्राणायाम प्रत्याहार धारणा
ध्यान समाध्यष्टांग योगानुष्ठान निष्ठा चक्रवर्ती अनाद्य विच्छिन्न श्री शंकराचार्य गुरु परंपरा अष्टांग प्रणामान् समर्पयामः विद्युद्दाम समप्रभां मृगपदे स्कन्धस्थितां भीषणां कन्या विकरवालकेट विलसद्धस्ताभिलासेवितां हस्तैश्चक्रगदालिखेट विशिखां चापङ्गुणन्तर्जनीं बिभ्राणामनलात्मिकां श्रीधरां दुर्गां त्रिनेत्रां भजे चक्रगदेषु चापपरिघान् शूलं भुषण्डीं शिरः शङ्खं सन्दधतीं करे स्त्रिनयनां सर्वाङ्गभूषावृताम् हस्तास्मद्युतिमास्य पाददशकां सेवे महाकालिकाम् यामस्तौ स्वविदेहरो कमलजो हन्तुं मधुं कैटभम् अक्षस्रक्परशृङ्गरेषु कुलिशम् पद्मं धनुष्कुण्डिकाम् दण्डं शक्तिमसिञ्चतुर्मजलजम् घण्टां सुयाभाजनम् शूलं पाशसुदर्शने च दधतीं हस्तैर्प्रसारणम् सेवे शैरिभमर्दिनीमिह लक्ष्मीं सरोदस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुस्सायकम् हस्ता शीतांशुतुल्यप्रभा गौरी देह समुद्भवा त्रिजगदा आधारभूता महा पूर्वामत्र सरस्वती मनुभजे शुम्भानिजयित्यार्थिनी देवीं वाचं जनयन्त देवास्तां विश्वरूपाः पशवो वदन्ते मन्त्रेशमोर्जन्दुहानाधेनुर्वाकस्मानुपतिष्ठतयतो मुहूर्तस्य मुहूर्तो अस्तु तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं तदेव लक्ष्मीमेलं घ्रियगो स्मरामि यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धराः तत्र श्रीर्विजयो भूतिर्ध्रुवाणि धर्मधर्मवान् सकल कल्याण भाजन यत्र जायते सर्वकार्येषु नास्ति तेषां मङ्गलम् तेषां मृदिस्थो भगवान् मङ्गलाय तनो हरिः हस्तेषां कुतस्तेषां पराभवाः देवरश्यामो हृदयस्थो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदा लोकाभिरामो श्रीरामं भूयो भूयो नमाम्यहम् लंबोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डशूर्पकर्णो हेरम्बस्कन्दपूर्वदः षोडशैतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भे विवाहेन प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते शुक्लाम्बरधरं विष्णो शशिवर्णो चतुर्भुजो प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सितार्थसिद्ध्यर्थं भूयतो यस्सुरासुरैः विघ्नच्छते तस्मै गणाधिपतये नमः सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके त्र्यम्बके गौरि नारायणि नमोऽस्तुते लक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः हिरण्यगर्भाभ्यां
पुरन्दराभ्यां नमः शचे पुरन्दराभ्यां नमः अरुन्धरे वसिष्ठाभ्यां नमः जय सीतारामाभ्यां नमः स्वाहा वैश्वानराभ्यां नमः दुर्गायै नमः गणपतये नमः नेत्रपालाय नमः वास्तु पुरुषाय नमः అందరూ కూడా మనసులో మీ తల్లిదండ్రులకి నమస్కారం చేయండి మాతృభ్యో నమః पितृभ्यो नमः గురుభ్యో నమః आचार्येभ्यो नमः भारते करुणापात्रं भारते पदभूषणं भारते परमारूढं भारते तीर्थमाश्रये జగద్గురు శ్రీ శ్రీ భారతీ తీర్థ మహాస్వామినే నమః विद्या विनय संपन्नं वेतरागं विवेकिनं वन्दे वेदान्त तत्त्वज्ञं विदुषेखर भारते జగద్గురు శ్రీ శ్రీ విధుశేఖర భారతీ మహాస్వామినే నమః ఇష్టదేవతాభ్యో నమః कुलदेवताभ्यो नमः నామాధిదేవతాభ్యో నమః कर्माङ्गदेवताभ्यो नमः సర్వేభ్యో దేవేభ్యో నమః सर्वेभ्यो ब्राह्मणेभ्यो वेदविद्भ्यो नमो नमः దేవతీర్వై देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्ना श्रीलं कीर्तये देवता एव देवता प्रीणाति सर्वेभ्यः ब्राह्मणेभ्यः वेदविद्भ्यः नमो नमः करिष्यमान सहस्रचंडी पुरस्चरण आख्ये कर्मणि द्वितीय दिवसे कर्मणः आरंभ मुहूर्तः सुमुहूर्तः इति अनुगृह्णन्तु केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः केशवाय नमः नारायणाय नमः माधवाय नमः गोविंदाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः शंकराय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय नमः धोक्षराय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः इंद्राय नमः हरये नमः श्रीकृष्णाय नमः అక్షంతల వాసన చూసి వెనకాలకు వేసుకో మనకంట అక్షంతల వాసన చూసి వెనకాల ఇచ్చారా ఉత్తిష్టంతో భూత పిశాచాః एते भूमिभारकाः एतेषां विरोधेन ब्रह्म कर्म समारभे प्रणवस्य परब्रह्म ऋषेः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगाः अंगुल्याग्रे नासिकाग्रं सम्पेड्यं पापनाशनं प्राणायामविधिं प्रोक्तो ऋषिभिः परिकल्पितौ देवस्य विदास्माकं धियो धर्मादिगोचरे तस्येद्भर्गस्तद्वरेण्यमुपास्महे ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सुवस्रोपकारकरणाय सदार्थचित्ता ये विधते गुरुमे सुगन्धते ते कुर्वन्तु रामवर्गाय चिराय पापम् संग्राममृत्युमधिगम्य दिवं प्रयान्ते दुर्मैदान् विनिहंसेवि दृष्ट्वैव किन्न भवति प्रकरोति भस्म सर्वासुरान् प्रहिणोशिरस्त्रम् लोकान् प्रयान्ति रिपवो हीनस्रभूता इत्थं भवते श्रेयसाध्वी खड्गप्रभाविनिरस्फुरणैः शूलाग्रकान्तनिभैर्षोस्राणाम् यन्नागदावलयंशमदिन्दखण्डयोग्यानन्दमगलोकयातदेत दुर्वृत्तवृत्तशमनं तव देवशीलं रूपं तदेतविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्त्रदेव पराक्रमाणां वैरिष्वप्रकृतेवतया त्वमेत्थं येनोपमा भूतदेस्य पराक्रमस्य रूपं च शत्रुभयकार्यहारिकुत्र चित्ते कृपा समरष्टता दृष्ट्वा त्वय्येव देववरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणाभयमप्यपासमस्माकमन्मदसुरादिभवन् नमस्ते शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके
घण्टास्वरेण पाहितापद्यानि स्वरेण च प्राच्यां रक्षप्रतीक्षां च चण्डिके रक्षलक्षणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तधेश्वरी सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ते यानि चात्यन्तघोराणि ते रक्षास्मान् सदा भवम् खड्गशूलगदादीनि यानि चास्त्राणि चेऽम्बिके तदवल्लभसङ्गीतेरस्मान् रक्ष सर्वदा ऋषिरुवाच एवं स्तुतासुरे दिव्ये कुसुमेर्नन्दोद्भवैः अर्चितागताधारेदधागन्धानुलेपनैः भक्त्या समस्ते सृजते दिव्ये धूमैः सुधूमितान् प्राह प्रसाद सुमुखे समस्तान् प्रणतान् सुरान् देव्युवाच प्रीतान्द्रिताः सर्वे तस्मत्तोऽभिवाञ्छितम् देवावोचोः भगवत्या कृतं सर्वं न किञ्चित् वशिष्यते यदयन्यः दशत्रुरस्माकं महिषासुरः यदि चापि प्ररोदे अस्मयास्माकं महेश्वरी संस्कृता तन्नो हिंसेधा परमापदः यस्य वर्त्यस्त्ववेदे विस्वां स्तोषत्यवदाने तस्य वित्तर्दिविभवे धनदारादिसम्पदा वृद्धयस्वप्रसन्नात्म भवेदा सर्वदाम्बिके ऋषिरोवाच इति प्रसादितादेवे जगदोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभूवान्तर्हिता नृपा इत्येतत्कथितं भूपसम्भूता सा यथा पुरा देवी देवशयेभ्यो जगत्त्रयीदेशी पुनश्च गौरी देहात् सा समुद्भूता यथा भूत वधाय दुष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी दक्षिणश्वमयाख्यातं यथावत् कथयामि ते ह्रीं ॐ स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये शक्तिस्तुतिनाम चतुर्थः श्रीजगदम्बार्पणमस्तु ॐ क्लीं ऋषिरुवाच पुरा शुम्भनिशुम्भाभ्यामसुराभ्यां शलीपतेः त्रैलोक्ययज्ञभागाश्चादामदपराश्रयात् तामेव सूर्यतां तद्वदधिकारर्थयैन्दवम् गोमेन पथयाम्यञ्चक्रते वर्णस्य तामेव नर्थिञ्चक्रधर्मन्निकर्म च ततो देवाभिर्धूता भ्रष्टराज्यापराजिताः कृताधिकाराः श्रुतशास्त्राभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन्त्यपराजिताम् तयास्माकं वरोदत्तो यथापस्वस्मृता किलाः भवता नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा देवा हिमवन्तं नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रदुष्टुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रवृत्यै भद्रायै नीला प्रणदास्वदा रुद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याणे प्रदामृते गोर्मो नमो नमः नेरते भोभ्रां लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गभारायै सारायै सर्वकारिणी ख्याते तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यादिरुद्रायै नतास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायै शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः
या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततस्यै व्याप्त्यै नमो नमः चितिरूपेण या कृष्णवेदव्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरेर्पूर्वमभीष्टितं श्रया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्त्यापदः या साम्प्रतं चोद्धतैर्ताभिर्नमस्यते या तस्मृता लक्षणमेव हन्तिनः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरोवाच एवं स्मरादियुक्तानां देवानां तत्प्रमार्वती साधुमभ्यायोतो ये जाह्नव्यागमनन्दरा सा प्रवीता सुरासुरभवद्भिः सूयतेन्द्रः शरीरकोशश्चास्यासमुद्भूता प्रवीच्यवा स्तोत्रं वैतक्रियते शुम्भदैत्यनिरामृतैः देवैः समेतैः समरे निशुम्भेन पराजितैः शरीरकोशाद्यस्याः पार्वत्यादिसुताम्बिका कौशिकी समस्तेषु तो लोकेषु गीयते तस्यामिदनकायातकृष्णाभूत् सापि पार्वती कालिकी समाख्याता हिमाचलकृताश्रया ततोऽम्बिका परं रूपं बिभ्राणां सुमनोहरम् दलशरण्डो गुण्डस्य मृत्योषु मरुषुभयोः ताभ्यां शुम्भारिजाख्याता सातीव सुमनोहर काव्यास्ते श्रीमहाराजा भासयन्ति हिमाचलम् नैव तादृक्वचद्रूपं दृष्टं येन जितत्वमम् ज्ञायतां कापि सो देवी गृह्यतां चासुरेश्वर स्त्रीरत्नमतिजार्वङ्गी ज्योतयन्ती दिशस्पृशा सा तु तिष्ठति दैत्येन्द्रतां भवान् द्रष्टुमर्हति यानि रत्नानि मनोयोगजाश्वादीनि वै प्रभो त्रैलोक्येषु समस्तानि साम्प्रतं भान्ते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातरुश्चाय तथैवोच्चैश्रवाहयः विमानमहंसयुक्तमेतत्तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदासीत् वेदसोद्भुतं निधिरेश महापद्मः समानीतो धनेश्वरात् किञ्जलगिरीतदौचाभ्यर्मालामम्लानमङ्गलान् छत्रं देवारणङ्गेः काञ्चनस्रावितिष्ठते तथायं स्यन्दनवरो यः पुरासीत् प्रजापतेः मृत्योरुक्रान्तानामशक्तिः शत्रुयाहुता पाशसलिलराज्यस्य भातुस्तपरिग्रहे शिशुम्भस्याब्धिजाताश्च रत्नजातयः वह्निरपि ततोभ्यमग्निशोचे च वाससि एवं दैत्येन्द्ररत्नानि समस्तान्याहुतानि ते स्त्रीरत्नमेधा कल्याणी त्वयाकस्मान्न गृह्यते ऋषिरोवाच निशम्येति वचः शुम्भस्तदा चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेति च वक्तव्या सा गत्वा वचनान् मम यथा चाभ्येत सम्प्रीत्या तथा कार्यं त्वया लघु सतर्कत्वा यत्रास्ते शैलोद्देशे दिशोभने तां च देवीं तनप्राहश्रक्ष्णं हृदया गिरा दूतौवाच देवीदेवेषु शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्य तत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यस्तदा देवयोनिषु निर्जिताखिलदैत्यानि सयदाः शृणुष्वदः मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानहं सर्वाद्वाश्नामि पृथक् पृथक् त्रैलोक्ये पुररत्नानि मम वश्यान्यशेषतः तथैव गजरत्नं च हृदं देवेन्द्रवाहनं क्षीरोदपदाभूतमश्वरत्नमावैः उच्चैश्रवसंज्ञं तत्प्रणिपत्य समर्पितं यानि चान्यानि देवेषु गन्धर्वेषु मृगेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतान् त्वां देवी लोके मन्यामे वयं सात्वमस्मानुपागच्छयितो रत्नभुजोऽयं मां वा मानुषं वापि निशुम्भमुरुविक्रमं भजत्वञ्चलापानि रत्नभूतासु वै यथा परमैश्वर्यपदं प्राप्स्यते पद्मविग्रहात् एतद्बुद्ध्या समालोच्य पद्मविग्रहतां प्रजा ऋषिरुवाच देवी गम्भीरान् तस्मिता जगौ दुर्गा भगवती भद्राये दन्धार्यते जगत् देव्युवाच सत्यमुक्तत्वयानात्रमिथ्या किञ्चित् प्रयोजनं त्रैलोक्याधिपतिशुम्भो शुम्भः शापितादृशः किन्त्वत्रयप्रतिज्ञातमिथ्या तत्त्वेदम्
रामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मानेति संग्रामे यो मे दर्पं व्यमोहति यो मे प्रतिबलो लोके समे भर्ता भविष्यति तदा गच्छति शुम्भो वा महाबलः माञ्जित्वा किञ्चिरेणात्र पाणिं गृह्णातु मे लघु दूत उवाच अवरितासमेव त्वं देवी पुरोहिमाकृतः त्रैलोक्येकमुपमास्तिष्ठेदग्रे शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवानवैयुधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेकिका इन्द्राद्या सकला देवास्तस्थुर्येषां संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयास्य सर्वमुखम् सा त्वं गच्छ मयेवोक्ता पार्श्वं शुम्भनिशुम्भयोः एषा कथशनन्दोहकौरवागमिष्यसि देव्युवाच एवमेतद्वरे शुम्भो निशुम्भः शापितादृशः किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते सर्वमाददः तदा चक्ष्वासुरेन्द्रायुष्युक्तं करोतु यत् स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये देव्या दूतसंवादो नाम पञ्चमः श्रीजगदम्बार्पणमस्तु ॐ ऋषिरुवाच इत्यागरणवचो देव्या सदूतो नरसिंहवरदः समाजष्टसमागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्य सुरार्तः सर्वोदप्रादैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं सुसैन्यपरिवारदः तामायबलादृष्टाङ्केशागरशविमलां तत्परित्राणदः कश्चिद्यो तिष्ठते परः सहन्तव्यो मरो वा भीक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तः शीघ्रं सदैत्यो धूम्रलोचनः वृतशिष्ट्या सहस्राणां वसुराणां नृतय्यो सदृष्ट्वातान्तो देवी जलसंस्था जगादोचे प्रयाहि मूलं शुम्भनिशुम्भयोः न चेत् प्रीत्याधिभवति मद्भक्तारुपैश्री ततो बलान्यामेषकेशाकर्षणविकलां देव्युवाच दैत्येश्वरेण प्रीतो बलवान् बलसमृद्धः बलान्यैषि मामे वन्दनः किन्ते करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽभ्यतावत्तामृतो धूम्रलोचनः हुङ्गारेणैव तं भस्मसा चकाराम्बिका तदा अथ गर्धं महासैन्यवसुराणां तथाम्बिका ववर्षसायकैस्तीक्ष्णैः तथा शक्यपरश्वैः ततो धृतशतः कोपात् कृत्वा नादं शुभैर्वं पपातासुरसेनायां सिंहो देव्यास्तु वाहनः कांश्चित्तरप्रहारेण दैत्यानास्येन चापरान् आक्रान्त्याचादरेणान्यां जघासमहासुरान् केषाञ्चित् पाठयामास नखे गोष्ठानिकेसरे तथा तलप्रहारेण शिलां कृतवान् पृथक् विच्छिन्नबाहुश्रुतकृतास्ते तथा परे मभोजलधनगोष्ठादन्येषां कृतकेसरः क्षणे तद्बलं सर्वं क्षेन्नीतं महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसरं देव्या निहतं धूम्रलोचनं वलं चक्षैतकृत्स्नं देवी केसरिणा ततः चुकोपदैत्याधिपतिः शुम्भप्रस्फुटिताधरः आज्ञापयामास चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबले भोमे परिवारितो तत्र गच्छत गत्वा सहस्रमानीकानुभो केशेष्वाकृष्यभावायुधिवः युधि तदा शेषायुधैः सर्वैर्विहन्यताम् श्रीश्यामतायां दुष्टायां सिंहे विनिपातने शीघ्रमागम्यतां बद्धागृहीत्वाम्बिकाम् स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये षष्ठः श्रीजगदम्बार्पणमस्तु ॐ ऋषिरुवाच आज्ञप्तास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युदायुधाः चतुषस्ते ततो देवी मीषद्धासां व्यवस्थितां सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वादां समादातुमुद्यमं चक्रुर्थिताः आकृष्टतापाशधरास्तथान्येन तत्समीपकाः ततः कोपञ्चकारो चेरम्बिका दानवीं प्रति कोपेन चास्यावदनं वशीवर्णमभूत्तदा भ्रुवणीरुणिदा तस्य ललाटफलकाकृतं कालीकरालवदनानिष्क्रान्तादिवासिनी विचित्रखड्गान्धरा नरमाला विभूषणा दीपजन्मपरिहानाशुष्कमासादिभैरवा अतिविस्तारवदनादिभुवानभीषणा निमग्नारकथेनानादापूर्तिमुखा सावेगेन प्रभृता घातयन्ती महासुरान् सैन्यतलसुरारीणामभक्षेत तद्बलं पार्श्विग्राहांशशक्रायोधघण्टा समन्वितान् समालायिकास्तेन मुखे चिक्षेपवाणान् तथैव योधं दुर्गेरथं सारथिना सह निक्षिप्य वक्रे दशनैश्चर्वयन्त्यतिभैरवम् एकञ्जग्राहकेशे शुग्रीवायामधजापरम् पादेनाक्रम्य चैवान्यपुरसान्पोधयत्
तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्राहसुनैर्मधुरान्यपि बलिनां तत्परं सर्वमसुराणां दुरात्मनां ममर्ताभक्षेत्यान्यानन्यांशाताडयत्तथा असिनानि हता केचित् खड्वाङ्गताडिताः जग्मरविनाशमसुरा दन्ताग्राभिहतास्तः क्षणेन तत्परं सर्वमसुराणां निपातितं दृष्ट्वा चण्डोऽभिरुद्रावताङ्गालीमतिभीषणां शरवर्षैर्महाभीमैर्भीमाक्षीं तां महासुरः साधयामास चक्रेशमुण्डः क्षिप्तैः सहस्रतः तानि चक्राण्यनेकानि विषमानानि तन्मुखं बभुर्यथार्कबिम्बानि सुमहो निघनोदरं ततो जहासाक्षाभीमभयवनादिनी काले करालवदनादुत्तस्य ससोज्ज्वला उत्थाय च महासिंहं देवी चण्डमधापदा गृहीत्वा चास्य केशेषु शरस्तेनासिनाच्छिनत अथ मण्डोऽभ्यरावत्ता दृष्ट्वा चण्डं निपातितं तमप्यवादयत् भूमौ सा खड्गाभिहतं वृषा अथ शेषं तदसैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च सुमहावीर्यं दिशो भेदे भयातुरं शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टः समिश्रमभ्येत्य चण्डिका विजातवातो चण्डमुण्डो महापशु युद्धयज्ञे स्वयं शुम्भनिशुम्भं च हनिष्यसि ऋषिरुवाच तावानीवतु दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणीं ललितं चण्डिकावचः यस्मात् चण्डं च मुण्डं च गृहीत्वा त्वमुपागता चामुण्डेतु ततो लोके ख्याता देवी भविष्यसि स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये सप्तमः श्रीजगदम्बार्पणमस्तु। ॐ ऋषिरुवाच चण्डे च निहिते दैत्ये मुण्डे च विनिपातते बहुलेषु सैन्येषु भेदे सुसुरेश्वरः ततः कोपराधीरचेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वदैत्याशरशेतिरुदायुधाः कम्बूनां चतुरशीतिनिर्यान्तस्वपदेर्वृताः कोटिवीर्याणि पञ्चासुराणाम्। కాంచీపురం వరలక్ష్మి వారు సమర్పించు సహస్ర చండీ యాగంలో ఒక చిన్న విరామం. యా కుందేందు తుషార